గణేష్ నవరాత్రుల సందర్భంగా కొన్ని వెరైటీ వినాయకుడి విగ్రహాలు కనిపించాయి. ఆ వెరైటీ ఏంటంటే ఈ విగ్రహాలు కదులుతాయన్నమాట. ప్రకాశం జిల్లా కనిగిరి పట్టణంలోని బోయపాలెంలో ఈ కదిలే వినాయకుడిని తయారు చేశారు. గణేష్ విగ్రహానికి వెనుక వైపు సుదర్శన చక్రం తిరుగుతూ ఆకట్టుకుంటూ ఉండగా ఆశీస్సులు ఇస్తున్నట్లు వినాయకుడి చేయి కదులుతూ ఉంది. విగ్రహానికి కుడివైపేమో గుండెలను చీలుస్తూ సీతారాముల విగ్రహాలను చూపిస్తాడు హనుమంతుడు. ఈ శ్రీరాముడితో విగ్రహాలతో కూడిన గణేశుడు అందరినీ ఆకర్షిస్తూ ఉన్నాడు. మరి ఈ భారీ గణేశుడి విలువెంతనుకున్నారు? అక్షరాల 4 లక్షల రూపాయలు. 22 అడుగుల భారీ విగ్రహాన్ని ప్రతిష్ఠించారు. ఈ విగ్రహం అందరినీ ఆకట్టుకుంటుంది. अक्षतां समर्पण हरिद्राजून कुंकुमाविलेपन गंधोद्भरं दुरादर्शनं तुष्टां ईश्वरी सर्वभूतानां तां प्रभवे श्रीगंधं समर्पण हरिद्राजून कुंकुमाविलेपन समर्पण पुष्पैः पूजयामि सुमुखनागविलाम्बरं विघ्नविनायकं धूमकेतनं पार्श्वकृतं हेरमस्मन्द्रं महागन्धनकरचर्वादयकं गुरुमुजा गौरवं हेरमवेणलम्बरं निर्गणनं सूरकण्डं पादनासमगयक्तरक्तनं विघ्नत्रयं शिल्पकर्णकनं सर्वाङ्गामजवक्रदण्ड महाकायकोटि सूर्यसमप्रभो निरुद्धिनं कुर्मैदेव सर्वकार्ये सर्वदा गणानां द्वाकरपति कुम्भाङ्गं वस्त्रवस्त्रं ज्येष्ठाजं ब्रह्मणां ब्रह्मस्पदान् श्रुण्वन्नोदिविशेषं महागणपतये नमः। ओं विनायकाय नमः विघ्नराजाय गौरपुत्राय नमः स्कन्धाग्राय नमः दक्षिणाध्यक्षाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणाय नमः दैवज्ञाय नमः मुनिसुताय नमः भक्तविघ्नविनाशाय नक्षत्राय नक्षत्राय नमः इन्द्रश्रीवान् मानकराय सर्वसिद्धाय सर्वात्मनां सृष्टिकर्ताय नमः देवादाय नमः अनेकसिद्धाय सिद्धाय सिद्धास्य समस्तनं बीजपुरफलदाय वरदाय नमः शास्त्रं किरणलम्बरं शुभगणं हरे नमः ब्रह्मनित्याय कालाय नमः ग्रावदिने कामिने नमः सोमसुरावलोचनं बालांसुराय चन्द्रमां राजेन्द्राणि रञ्जने कौलसुमं सज्जनमिके इनदायदायन दान्तनदामरं श्रीधनाजन सुदरकुला वेद्रेण जटलेन कर्कलवासन चन्द्रवसुं सोमणे सोमेन भक्तां दीराना ग्रह अब हम अर्धनाक्षतांसमार्ग्यं समर्पयामि पादं समर्पयामि आज विनवाचनं शुद्ध कृष्णान् समर्पयामि वस्त्रे गुणताक्षतां समर्पयामि अक्षतां समर्पण हरिद्राजून कुंकुमाविलेपन गंधोद्भरं दुरादर्शनं तुष्टां ईश्वरी सर्वभूतानां तां प्रभवे श्रीगंधं समर्पण हरिद्राजून कुंकुमाविलेपन समर्पण पुष्पैः पूजयामि सुमुखनागविलाम्बरं विघ्नविनायकं धूमकेतनं पार्श्वकृतं हेरमस्मन्द्रं महागन्धनकरचर्वादयकं गुरुमुजा गौरवं हेरमवेणलम्बरं निर्गणनं सूरकण्डं पादनासमगयक्तरक्तनं विघ्नत्रयं शिल्पकर्णकनं सर्वाङ्गामजवक्रदण्ड महाकायकोटि सूर्यसमप्रभो निरुद्धिनं कुर्मैदेव सर्वकार्ये सर्वदा गणानां द्वाकरपति कुम्भाङ्गं वस्त्रवस्त्रं ज्येष्ठाजं ब्रह्मणां ब्रह्मस्पदान् श्रुण्वन्नोदिविशेषं महागणपतये नमः। ओं विनायकाय नमः विघ्नराजाय गौरपुत्राय नमः स्कन्धाग्राय नमः दक्षिणाध्यक्षाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणाय नमः दैवज्ञाय नमः मुनिसुताय नमः भक्तविघ्नविनाशाय नक्षत्राय नमः इन्द्रश्रीवान् मानकराय सर्वसिद्धाय सर्वात्मनां सृष्टिकर्ताय नमः देवादाय नमः अनेकसिद्धाय सिद्धाय सिद्धास्य समस्तनं बीजपुरफलदाय वरदाय नमः शास्त्रं किरणलम्बरं शुभगणं हरे नमः ब्रह्मनित्याय कालाय नमः ग्रावदिने कामिने नमः सोमसुरावलोचनं बालांसुराय चन्द्रमां राजेन्द्राणि रञ्जने कौलसुमं सज्जनमिके इनदायदायन दान्तनदामरं श्रीधनाजन सुदरकुला वेद्रेण जटलेन कर्कलवासन चन्द्रवसुं सोमणे सोमेन भक्तां दीराना ग्रहवैसन सिद्धिदेकं दुर्वावलेपन मुद्रण सलेन्द्रमदर्शन किरणपांसन सलाने सुधाकरेण विधेयनोनागरये कुमितं सूरकण्डेन सामसं नामोषं परस्मैन सुरतनं जिदमय विग्रहण समस्तदेवराय नमः मायिने नमः मुष्पाय नमः कृष्णाय नमः प्रसन्नात्मने नमः विघ्नेश्वर समस्तोत्रयशतनामार्चनं समर्पं धूपमाग्रापयामि दीपं दर्शयामि धूपदीपानन्तरं बलनैवेद्यं